अथ चतुःपञ्चाशत्तमं दशकम् त्वत्सेवोत्कः सौभरिर्नाम पूर्वम् कालिन्द्यन्तर्द्वादशाब्दम् तपस्यन् मीनव्राते स्नेहवान् भोगलोले तार्क्ष्यम् साक्षादैक्षदग्रे कदाचित् त्वद्वाहन्तम् सक्षुधम् तृक्षसूनुम् मीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता। तस्मिन् काले कालियः क्ष्वेलदर्पात् सर्पाराते कल्पितं भागमश्नन् तेन क्रोधात्त्वत्पदाम्भोजभाजा क्षिप्तस्तद्दुरापम्पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षा विक्षताः क्ष्वेलवेगात् पक्षिभ्राताः पेतुरभ्रे पतन्तः कारुण्यार्द्रं त्वन्मनस्तेन जातम् काले तस्मिन्नेकदासीरपाणिम् मुक्त्वा याते यामुनं काननान्तम् त्वय्युद्दामग्रीष्मभीष्मोष्मतप्ताः गोगोपालाव्यापिबन्क्ष्वेलतोऽयम् नश्यज्जीवान् विच्युतान् क्ष्मातलेतान् विश्वान् पश्यन्नच्युतत्वं दयार्द्रः प्राप्योपान्तं जीवयामासिधद्राक् पीयूषाम्भो वर्षिभिः श्रीकटक्षैः किञ्किञ्जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गं दृष्टनाना प्रभावाः गावश्चैवं लब्धजीवाः क्षणेन स्फीतानन्दास्त्वाञ्च दृष्ट्वा पुरस्तात् द्रागावब्रुः सर्वतो हर्षबाष्पम् व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिदानन्दमूर्च्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देत्युक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गैरस्तरोगांस्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात्पाया वायुगेहाधिवास। इति श्रीमन्नारायणीये कालियस्य कालिन्दी प्राप्तिः तथा विषबाधा चेति चतुःपञ्चाशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते।